जीवस्वतम् मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते दिवं यत्पृथिवीं मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते भूमिं चतुर्भृष्टिं मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते चतस्रः प्रदिशो मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते समुद्रमन्नवं मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते मरीचे भवतो मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते अपो यदोषधीर्मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते सूर्यं यजुषसं मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते पर्वतान् बृहतो मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते विश्वमिदं जगन्मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते पराः परावतो मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे यत्ते भूतं च भव्यं च मनो जगामदूरकम् तत्तावर्तयामसीह क्षयाय जीवसे प्रतरन्नवीयस्थातारेव क्रतुमदारथस्य अधर्चमानमुत्तवीर्त्यर्थम् पराधरं सुनिर्जिहीताम् तामन्वराजेनि जीवन्बन्धं करामहे सुपूरुधस्रवांसि तानो विश्वानि जयितामत्तपराधरं सुनिर्जिहीताम् अभीष्वा अर्यः पौंसीर्भवे वद्योर्न भूमिं गिरयो नाग्रान् तानो विश्वानि जयिताचिकेतपराधरं सुनिर्जिहीताम् मोषसोममृत्यवे पराधाः पश्ये मनसूयमुच्चरम् तम् युधिर्हितो जरिमासूनो अस्तु परातरम् सुनिर्जिहीताम् असूनीते मनो अस्मासु धारय जीवात वेषस्प्रतीरान आयुः कारन्दिनः सूर्यस्य संकृति घृतेन त्वं तन्वं वर्धयस्व असूनीते पुनरस्मासु चक्षुः पुनः प्राणविहनो देहि भोगम् योक्पश्येम सूर्यमुच्चरम् रमणो मते मृणयानस्वस्ति पुरन्नो असुम् पृथिवी ददातु पुनर्ज्योर्देवी पुनरन्तरिक्षम् पुनः सोमस्तन्वम् ददातु पुनः
पूजामध्या आय्या स्वस्तिः सम्रोदसी सुबन्धवे यज्ञस्य मातरा भरदामपयद्रपोद्यौ पृथिवीक्षमारपोमोषु ते किञ्चनाममते अवद्वके अवद्विकादिवश्चरन्ति भेषजा क्षमाचरिष्ये कथम् भरतामभयद्रपोद्यौ पृथिवीक्षमारपोमोषु ते किञ्चनाममते समिन्द्रेण जगामनड्वाहम् च आवहदुशीनराण्यानाः भरतामभयद्रपोद्यौ पृथिवीक्षमारपोमोषु ते किञ्चनाममते आजनम् प्रेषसम् कृतम् माहीनानामुपस्तुतम् अखरन्नविभ्रतो नमः असमातिम् नितोषरम् द्वेषम् नियजिनम् रथम् भजेरथस्य सत्त्वादिम् योजनान्महिषाम् कीवादिलश्चौपवीरवान् उदापवीरवान् युधा यस्येक्षागुरपव्रते रेवान्मराज्येधते दिवीव पञ्चकृष्टयाः इन्द्रक्षत्रासमादिषु रथः प्रोष्ठेषु धारय दिवीव सूर्यम् दृशे अगस्त्यस्य नक्तयसत्येजुनक्षिरोहिता वनेन्यक्रमेरभिविश्वान् राजन्न राधसाः यजम् मादायम् पितायम् जीवादुरागमत् इदम् तव प्रसर्पणम् सुबन्धवे हिनिरीः यथा युगम्बरत्रजानह्यम् जिधरुणायकम् एवादाधारते मनो जीवातवेन मृत्यवेशो अरिष्टतातये यसेयम् पृथिवीमहि दाधारे मान्वनस्पतीन् एवादाधारते मनो जीवातवेन मृत्यवेथो अरिष्टतातये यमादहम् वैव स्वधा सुबन्धोर्मनाभरम् जीवातवेन मृत्यवेथो अरिष्टतातये ज्ञा अग्वातो वादिन्यक्तमति सूर्याः नीचीनामज्ञादुहेन्यग्भवतु ते रपाः अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्दनः इदमित्थारौद्रम् भूर्तवचा ब्रह्मत्वत्वादच्चामन्तराजौ प्राणायदस्य पितरा मङ्गलेष्ठाः पर्षद्वक्ते अहन्ना सप्तहोतॄन् तयेद्दानायदभ्यायवन्दन् चवानः सूदैरमिवीतवेदिम् पूर्वयानो भूर्तवदस्तमः चोदो नरेतयितवूदिनिषत् मनोनयेषु भवनेषु जिह्वम् विभस्सच्चावनुतोद्भवन्ता आयस्वर्याभिस्तु विभ्रह्मो अस्याश्रीनीतादिसङ्गभस्तौ
कृष्णायद्गोष्वरुणेषु सीदद्दिवो न पाताश्विनाहुवेवाम् गीतम् मे यज्ञमागतम् मे अन्नम् भवन्वाम् सानेशमस्मृतध्वु प्रतिष्ठयस्य वीरकर्ममिष्टदनुष्ठितम् नर्यो अपौहत् नस्तदा बृहति यत्कनाया दुहितुरा अमोभृतमनर्वा मध्यायत्कत्वमभवदपीके कामम् कृण्वाणे वितरीयुपत्या नानग्रेतो जगदुर्भियन्तासानो निषिक्तम् सुकृतस्य योनौ इजायत्स्वाम् दुहितमधिष्ठन् क्षयारेतः सञ्जग्मानो निषिञ्जत् स्वाध्यो जनयन् ब्रह्मदेवास्तोष्पतिम् प्रतपाम् निरदक्षन् तरीम् मृडानभेनमस्य दाजौ स्मदापरैदपदभ्रजेताः शरत्वदानदक्षिणापराभ्यन्नतानुमे वृधन्यो जगृभ्रे मक्षोणवन्यप्रजायामुपद्भिरग्निम् नग्नमुपसीददूधाः सनीते ध्वम् सनीतोतवाजम् सधत्ता यज्ञे सहसाय वीयुत् मक्षोगणायाः सख्यम् नवद्वारम् वदम् तर्कयुक्तिमग्मन् जिवर्गासो यमुपगोपमागोरदक्षिणासो अच्युतादुदुक्षन् मक्षुगणायाः सत्यम् नवीयो राधो नरेतमित्तूरण्यन् सुधियत्तेरेग्नाय जन्तसपर्दुघायाः पयमुश्रियायाः पश्चायत्पश्चावियूता बुधम् ते ब्रवीति भक्तवीरराणः वसोर्वसुत्वाकारवो नेहा विश्वम् विवेष्ट्रिद्रवीणमुपक्षु अतगिनस्य परिषद्वानो अग्मन् पुरुषदम् तो नाषदम् विभित्सन् दृष्टस्य सङ्ग्रसितमनर्वा विदत्पूर्वप्रजातस्य गुहायते भर्गो हनामोदयस्य देवाः स्वाहान्नये त्रिषधस्ते निषेदुः अग्निर्हनामोदजातवेदाः श्रुधीनो होतर्नृतस्य होताधृक् दत्त्या रौद्रावर्तिमन्तानासत्याविन्द्रपूर्तये जगध्यै मनुष्वद्रक्तपरिहिषेणरानामन्दूर्दप्रायसा भिक्षुजज्ञूः अयम् स्तुतो राजावन्ति मेधापश्च विप्रस्तरधिस्वसेतुः रक्षीवम् तम् रेजयत्सो अग्निम् नेमिन्न चक्रमर्वतो रघुद्रो तद्दिबन्धर्वैतरणो यष्टादवद्गम् धेनुमस्त्वम् गुहध्यैः संयम् मित्रावरुणाविन्दमुक्थैर्ज्येष्ठेभिरर्यमनम् वरूथैः तद्बन्धुस्तूरद्दिविते धियम् धानाभाने दिष्टोरपजिप्रवेणन् कानो नाभिः परमास्य वाघाहम् तत्पश्चाकथितश्चीदास
यं मेनाभिरिह मे सदस्तमिमे मे देवा अयमस्मि सर्वाः विजाः प्रथमजातस्येनं धेनुवनुगज्जायमाना अधासु मन्त्रो रतिर्विभावावस्य दिग्विवर्तनिर्वणेषाढ ऊर्ध्वायच्छ्रेणन्नसि शुद्धम् भक्षो स्थिरम् से वृथम् सूतमाता अधाराममुपमातिम् कणाया अनुष्वान्तस्य कस्य जित्परेयोः वित्वम् सद्रविणो नस्तय्यास्वर्गस्य वावृधे सूनृताभिः अधत्वमिन्द्रविद्या अस्मान्महोराजे नृपते वज्रबाहुः शिक्षातनामघो नः पारिशूरेण नेहसस्ते हरिवो अभिष्टौ अधयद्राजानागविष्टौ सरस्सरण्यः कारवेजरण्यः प्रेष्ठस्य क्रीडाम् बभूवपराचमक्षदुतपर्षदेनाय अधान्तस्य पुष्टौ वृथारेभम् दयीमहेतसूनो रण्यरस्य सूर्यरस्तो विघ्नश्चाधिश्रवदश्च सातौ युवोर्यदि सख्यायास्मे श्रद्धायस्तोमम् विदुषे नमस्वान् विश्वत्रयस्मिन्नाहिरस्य बीजे पूर्वीवरातुर्दासः सुनृतायै सगृणानो अद्भिर्देववाणिति शुभम् धर्मसा सूक्तैः अर्धदुःखैर्वचोभिराहिनोनम् यद्वैः विपयसमुस्यायाः अभूषणो महोयजत्रा भूतये वासभूतये सजोषाः देवाजायता वियन्तो ये स्थानि चेतारो अमूराः भद्रन्नो अपि वाचयमनाः हरिः ये यज्ञेन दक्षिणया समक्ता इन्द्रस्य शक्यममृतत्वमानसा तेभ्यो भद्रम् गिरसोमो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः युगागनम् वितरो गोमयम् वस्त्रितेनाभिन्दन् परिवत्सरे परम् दीर्घायुत्वमङ्गिरसोमो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः जनतेन सूर्यमारोहयम् दिव्यः प्रसयन् पृथिवीम् मातरम् वि सुप्रजास्तमङ्गिरसोमो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः अयम् नाभावदति भर्गो गृहे देवपुत्रा ऋषयस्तच्छृणोतन सुब्रह्मण्यमङ्गिरसोमो अस्तु प्रतिगृह्णीतमानवम् सुमेधसः विरूपासयिदृगायस्तयुग्रम् धीरवेपदः ये अङ्गीरसस्तु नभस्ते अग्नेः परिजग्गिरे ये अग्नेः परिजग्गिरे विरूपासो दिवस्परि
नवद्भोनुजसर्गो अङ्गीरस्तमस्तचा देवेषु मंहते इन्द्रेण युजानि सृजन्तमाघतो व्रजङ्गो मन्दमश्विनम् सहस्रम् मे ददतो अष्टकन्या अस्रवो देवेष्वक्रता प्रणोदम् जायतामयम् मनस्तोत्मे मरोहतु यः सहस्रम् शताश्वम् सद्यो दानायमम्भते गतमस्त्रोतिकश्चन दिवजीवसाम् मानभम् लावण्यस्य दक्षिणाभिसिन्धूरिव पप्रते तथा परिविषे स्वद्दिष्टि गोपरीरसा यजुस्तुर्वश्च मामहे सहस्रदाग्रामणीर्मालिषन्मनः सूर्येनास्य यतमानैतु दक्षिणा साम्येर्देवाः प्रतिरन्त्वायुर्यस्मिन्नः श्रान्ता असनामवाजम् रापतो चेति क्रीडन्त आप्यमुदनः प्रीता सोजनीमाभिवस्वतः ययातेर्येण हुष्यस्य बर्हिषि देवा आसते ते अधिब्रुवन्तु नः विश्वाहि वो नमस्यानि वन्द्यानामानि देवा उत यज्ञियानि वः ये स्थजाता अधीजेरभ्यस्परिये पृथिव्यास्ते मयिह श्रुताहम् येभ्यो माता मधुमत्पिन्वते पयः पीयूषम् जौरदीनिरद्रिबर्हाः उक्थसुष्मान् मृडभरान् स्वप्नदस्तान् आदित्यान् अनुमदा स्वस्तये विचक्षसो अनिमिषन्तो अर्हणा बृहद्देवासो अमृतत्वमानसो ज्योतिरथा अहीमाया अनागसो दिवो वष्मानम् वसते स्वस्तये सम्राजो ये सुवृधो यज्ञमाययुरपरिष्कृतादधिवीक्षणम् आविवासनमसाधु मृत्युभिर्महो आदित्या अदितिम् स्वस्तये को भस्तोमम् राधधियम् जुजोषध विश्वे देवासो मनुषो यतिष्ठन भोगोद्भरम् तु विजातारम् करद्यो नः पर्षदत्यम् स्वस्तये येभ्यो होत्राम् प्रथमामाये देवनः समिद्धाग्निर्मनसा सप्तहोत्रिभिः आदित्या अभयम् ब्रह्म यच्छदुगानः कर्तदुपथा स्वस्तये यजीषीरे भुवनस्य प्रचेतसो विश्वस्य स्थातुर्जगतश्चमन्तवः येन कृता सकृतादेन तस्पर्यज्ञादेवादप्युकृता स्वस्तये हरेष्विन्द्रम् सुभवम् हवामहे भोमुषम् सुकृतम् दैव्यम् जनम् अग्निम् मित्रम् वरुणम् सातये भगम् जावा पृथिवी मरुतः स्वस्तये
सुत्रामाणम् पृथिवीम् जामनेहसम् सुसर्माणमदिकिम् सुप्रणीतिम् दैवीम् नामम् सरित्रामनागधमस्रवन्ती मारुहेमा स्वस्तये विशिष्टे यदत्ताधिवोचतोतयेत्रायद्भन्नो दुलेवाय अभिहृताः सत्यया वो देवहूत्याहुवेम शृण्वतो देवावसे स्वस्तये अपामी वामभविष्यामनाहुतिमपारादिम् दुर्भिरत्रामघायतः आरेले भाद्वेषो अस्मद्यूयोतनोरुणः शर्म यच्छता स्वस्तये अरिष्टः समर्थो विश्वयेधते प्रजाभिर्जायते धर्मनस्परि समादित्यासो नयसा सुमेतिभिरधिविश्वानि दुरिता स्वस्तये इन्द्रेवासो वासवाजसातौ यम् धूरसादामरुतो हिते धने आदर्यावाणम् प्रथमिन्द्रसानसिमरिष्यम् समारुहेमा स्वस्तये स्वस्ति नः पथ्यासु धन्वसुस्वस्या आत्सुवृजने स्वर्वति स्वस्ति नः पुत्रकृतेर्योनिषु स्वस्ति राजे मरुतो दधातन स्वस्ति रिद्धिः प्रपथे श्रेष्ठारेक्ष्वत्यभिया भाममेति तानो अमासो अरणे निपादुष्वामेषा भवतु देवगोपा देवाप्नते सूरवीवृधद्भो विश्व आदित्यादिते मनीषी ईशानासो नरो अमर्त्येनास्ताभिजनो दिव्योगयेन तथा देवानाम् कथमस्य यामानि सुमन्तु नाम शृण्वताम् मनामहे ओमेलादिकथमो नो मयस्वरत्वतमभूति अभ्यावत्तरि दूयन्ति कृतवो हृत्सु दीतजो वेनम् दिवेनाः प्रलयम् जादिशाः न मर्दिता विद्यते अन्येभ्यो देवेषु मे अधिकामा अयम् सदा राभासम् सम्पूर्णमगोह्यमग्निम् देवेभ्यमभ्यर्थसे गिरा सूर्यामासा चन्द्रमासाय मन्दिरैतृतम् वारमृतमत्तुमस्या तथा कविस्तु वीरभान् प्रजा गिरा बृहस्पतिर्वा बृहते सुभृत्तिभिः अजरेकवात् सुभवेभिर्विक्वाभिरभिः शृणोतु बुद्ध्यो ओहवीमणि रक्षस्यवादिके जन्मानि व्रते राजानामित्रावरुणाभिवाससि अतोऽर्थबन्धाः पुरुषो अर्यमा सप्तहो विषोरूपे रुजन्मसु तेन अर्वम् दोहवनश्रुतोहवम् विश्वे शृण्वन्तु वाजिनाभितद्रवः सहस्रसा मेधदादाभिवत्मना महोजे धनम् दमिषेषु जभ्रे वायुम् वदयुजम् पुरम् धिम्
सोमैः क्रुद्धम् सख्याय भूषणम् ते हि देवस्य सविदुःसवीमनिक्रतुम् सचम् ते सविदस्वचेतसः सप्तसहस्रानद्यो महीरवो वनस्पतीन् पर्वतान् अग्निभूतये दृशानुवस्त्रे दृश्यम् सदस्तारुद्रम् रुद्रेणो रुद्र्यम् भवामहे सरस्वती सरलसिन्धुरोर्विर्महो महीरवसायम् सुवक्षरणीः देवी लाभो मातरस्तुतजित्नवो घृतवत्पयो मधुमन्नो अर्चत उतमाता बृहद्दिवासृणोतु नस्पष्टा देवेभिर्जनेभिः पितावताः भुक्ष्यावाजोरथस्पतिर्भगो रण्वस्संवत्सरमानस्य पातुनः रण्वस्सं दृष्टो विद्वान् जीवत्कयो भद्रारुद्राणाम् मरुतामुपस्तुभिः गोभिक्षामयसर्वने स्वासदा देवासैराजासदेवहि याम् मेधिजम् मरुतलिन्द्रदेवादधातवरुणमित्रयूजम् आम् पीपयतपयसेवधेनम् विवेद्यो अधिरदेवासन् पुर्यङ्गप्रतियथादिदस्सरस्सजात्कस्य मरुतो विबोधत नाभायत्र प्रथमम् सन्नदामहे तत्र जाभित्वमदीर्दधारुणः देयित्या वा पृथिवी मातरा मही देवी देवान् जन्मना यज्ञे इवः उभे विभृदुभयमभयमभिः पुरोदेतांसिभिर्भिस्रनिन्द्रः निषाहोत्राविश्रामश्नो दिवाज्यम् बृहस्पतिर्यः पनीयसि त्रवायत्र मधुषदुच्यते बृहदवीभजन्तमतिभिर्मनेषिणाः एव कविस्तो वेदवाङ्द्रज्ञाद्रविणश्च रुद्रवीणसश्च कालः मुक्तेभिरजतमतिभिस्तविप्रोऽपि भजद्गयो दिव्यानि जन्म देवा पुनरे सूर्यविबुधद्गो विश्व आदित्यादिते मनीषी ईशानादो नरो अमर्त्येनास्ताः विजनो दिव्यो गजेन अग्निरिन्द्रो वरुणो मित्रो अर्जवा वायुः पूषा सरस्वती सजोषसः आदित्या विष्णुर्मरुदस्वर्बृहत् सोमो रुद्रो अदितिर्ब्रह्मणस्पतिः इन्द्राग्निवृत्रहत्येषु सत्पदीमिषोऽहिन्वानादन्वा आसवो गदा अन्तरिक्षम् मह्याभप्रुरोचसा सोमो घृतश्रीर्महिमानमीरयन् येषाम् हिमह्नामहतामनर्वणाम् सोमाङ्गियमृतज्ञानृतावृधाम् ये अप्सरमर्णवम् चित्तरादधस्तेनो रासन्ताम् महये सुमित्याः स्वर्णरमन्तरिक्षानिरोचनाद्या भूमि पृथिवीम् त्वम् भुरोजसा
वृक्षायैव महजम् तस्सुरातयो देवास्तवन्ते मनुजाय सूरयाः इन्द्राय शिक्षवरुणाय दासुवेदासं राजामनसा प्रयुच्छतः ययोर्धामधर्मनारोचते बृहत्ययो रुभे रोदसीनादसीवृतौ यागौर्वर्तनिम् पर्येति निष्कृतम् वयोदुहानावधीरभारतः साब्रब्रुवाणावरुणाय दासुरे देवेभ्यो दासद्धविषा विवस्वते दिवक्षसो अग्निजिह्वामृतावृधऋतस्य योनिम् विमृशन्त आसते भित्या अपाचक्रोजसा यज्ञम् च नित्यीतन्वीर्वामृजोः परीक्षिता पितरा पूर्वजावरीऋतस्य योनाशयधस्तमोगसा या पृथिवीवरुणाय संव्रते घृतवत्मजो महिराज बिन्वतः पर्जन्यावादा वृषभा पूरीषिणेन्द्रवायो वरुणो मित्रो अर्यमा देवादित्याम् अदितिम् गवामहे ये पार्थिवासो दिव्यासो अत्सुये अष्टारम् वायुवृभवोजवोहदेशै जागोदारागुषसम् स्वस्तये बृहस्पतिम् वृत्रघातम् सोमेधसामिन्द्रियम् सोम् धनसावूजीमहे ब्रह्मरामस्वम् जनयन् दवोषधीर्वनस्पतीम् पृथिवीम् पर्वताम् अपः सूर्यम् दिविरोहणम् तस्सुतानभार्यामृतामि सृजन्तो अधिक्षमि भुज्यमम् गदप्यकृतो विरश्विनास्यावम् पुत्रम् वद्धिमद्याजिन्वतम् अमद्यवम् विभदायो हतर्जवम् विष्णात्वा अम्बिस्वरकायावसृजतः आवीरवीदम् चतुरेकपादयो दिवो धत्ता सिन्धरावस्तमुद्रियाः विश्वे देवासस्रणवन्वजाम् दिवे सरस्वती सखधीभिः पुरन्ध्या विश्वे देवाः सखधीभिः पुरन्ध्या मनोर्यजत्रा अमृता हृदज्ञाः आदिराजो अभिराजस्वर्विदस्वा अर्गिरो ब्रह्म सूक्तम् युलेरत देवान् वसिष्ठो अमृतान् ववन्दे ये विश्वाभुवनाभिप्रतस्तुः तेनो नासन्दामुर्गाय मध्ययूयम् पादस्वस्तिभिः सदा नः देवान् सोमे बृहच्छ्रपतस्वस्तये ज्योतिष्कृतो अध्वरस्य प्रचेदसः देवावृधप्रदरम् विश्ववेदस इन्द्रज्येष्ठासो अमृतामृतावृधाः इन्द्रप्रसूतावरो न प्रसिष्टा ये सूर्यस्य ज्योतिषो भागमानसुः मरुत्याने वृजने मन्मधीमहिमाघो ने यज्ञम् च नयन्त सूरजाः इन्द्रावसुभिः परिपातु नो गयमादित्यैर्नो अदितिः शर्म यच्छतु
रुद्रो रुद्रेभिर्देवो रेणयाति न स्पष्टानोऽग्नाभिः सुविदाय जिन्वतु अदितिर्या वा पृथिवीर्दम् हरलिन्द्रा विष्णो मरुतस्वर्बृहत् देवान् आदित्यान् अवसे हवामहेमसून् रुद्रान् सवितारम् सुदंससम् सरस्वान् देभिर्वरुणो धृतव्रतः पूजा विष्णुर्महिमा वायुरश्विना अमृता विश्ववेदः सर्वनोऽयं संघरोधमं सः वृषायज्ञो वृषाणः सन्तु यज्ञिषा वृषाणो देवा वृषाणो हविष्कृताः वृषणाद्या वा पृथिवीर्तावरी वृषाः पर्जन्यो वृषणो वृषस्तुभाः अग्नीरो मा वृषणा वाजसादये पुरप्रशस्ता वृषणामुपब्रुवे यावीरे वृषणो देवयज्ञजाता नः सर्वत्रिबलोऽथं विरंसतः गौरताः क्षत्रिया यज्ञनिष्कृतो बृहद्दिवा अध्वराणामभिसृजाः अग्निहोतारऋतदापो अद्रुहोपो असृजन्ननो वृत्रतोर्ये या वा पृथिवी जनयन्नभिव्रता पवोषधीर्वनिनानि यज्ञिया अन्तरिक्षं स्वा अरापप्लुतये वसम् देवासस्तन्वीमामृजः धर्तारो दिवर्भवः सुहस्तावातापर्जन्यामहिषस्य संयतोः आपवोषधीः प्रतिरन्तु नो गिरो भगो राजर्वाजिनो यन्तु मेहवम् समुद्रसिन्धोरजो अन्तरिक्षमजयेकपात्तनयत्नवम् नवः अयर्बुद्ध्यस्मनवद्भजांसि मे विश्वे देवासभूतसूरयो मम श्यामभो मनवो देववीतये प्राञ्चम् नो यज्ञम् प्रणयत साधुजा आदित्या रुद्रावसवसुधा नवजिवा ब्रह्मदस्यमानानि जिन्वत देव्या होतारात्मसमा पुरोहितऋतस्य पन्थामन्वेति साधुजा क्षेत्रस्य पतिम् पृथिवे समीमहे विश्वान् देवान् अमृतान् अप्रयुच्छतः असृक्षासप्तद्रवद्वाचमक्रत देवान् नीलानारिवत्स्वस्तये नीलानीव ज्ञातयष्टा भवेत्यास्मे देवासो वधूनुदावसु देवान् वसिष्ठो अमृतान् ववन्दे विश्वाभुवनाभिप्रतस्तुः येनो रासन्तामरुगाय मध्ययूरम् पात स्वस्तिभिः सदा नः इमाम् धियम् सप्तशीर्ष्णीम् पितानरसप्रजाताम् बृहतीमाविन्दते तुरीयम् सृजनयद्विश्वजन्यायास्य मुख्यमिन्द्राय संसन्न इदम् संसन्तरिदीध्यानादिवस्पुत्रासो असुरस्य वीराः
इक्कम् प्रथमञ्जीरसो दधानायज्ञस्य धावप्रथमम् वानन्त हंसैरेव सखीभिर्भावदद्भिरस्मिन्मया नाभ्यस्यन् बृहस्पतिरभिगणिकृतग्राउतप्रास्तौलुश्च विद्वान् गायते अवोद्वाभ्याम् परयेकयागागुहातिष्ठम् तीरनृतस्य सेतौ बृहस्पतिस्तमसि ज्योतिरिच्छन्नुजस्रा कर्भिः तिस्रावाः इमिद्यापुरम् दयथेव पाचीम् निस्त्रीणि साकमुदधेरकृन्दत् बृहस्पतिरुषसं सूर्यङ्गाभर्तम् विवेदस्तनयम् निमद्योः इन्द्रो बलम् रक्षितारम् दुधानाम् करेणेव विचकर्तारवेण शेलाञ्जभिराश्रिरमिच्छमारोदयत्पनिमाकामुष्णात् सयीम् दत्तेभिः सखीभिः सुतद्भिर्गोदाय संविधानतैरदत्तः ब्रह्मणस्पतिर्विडाभिर्बराहैर्धर्मस्वेदेभिर्द्रवीणम् जानत् एतत्येन मनसा गोपदिङ्गायीयानासयुषणयन्तधीभिः बृहस्पतिर्मिथो आबध्यवेभिरुदुश्रिया असृजरस्तयुद्धिः तम् वर्धयन्तोपतिभिः शिवाभिः सिंहमीव नानदतम् तदस्ते बृहस्पतिम् मृडानम् सूरसातौ भरे भरे अनुमते वजिष्णम् यदा राजमदनद्विश्वरोपमाद्यामलक्षदुत्तराणि दद्मा बृहस्पतिम् मृडानम् वर्धयन्तो नानासन्तो विभ्रतो ज्योतिरासा सत्यामादृगम् कृणतावयोधैः किञ्चिज्जवधस्वेभिरेवैः पश्चामृधो अवभवन्तु विश्वास्तद्रोदसी शृणुतम् विश्वमिन्दे इन्द्रो मन्नामहतो अन्नवस्य विमूर्धानामभिनदद्भुतस्य अहन्न हिमलीनात् सप्तसिन्धोन् देवैर्द्यावा पृथिवीर्प्रावतम् प्रदो नभयो रक्षमाणावावदतो अभ्ययस्येव घोषाः यदिभ्रजो नोर्मयो मदन्त बृहस्पतिमभ्यार्कानावन् तङ्गोभीराङ्गिरसो लक्षमाणो भगजिवेदर्यमनम् निनाय जने मित्रो न दम्पती अनग्निबृहस्पते वाजयासूङ्ग्रि वाजौ साध्वर्यादिनिर्षिरास्पार्हास्पर्वन्नाः अनभज्यरूपाः बृहस्पतिः पर्वतेभ्यो वितूर्या निर्गावूपेयवमिव स्थितिभ्याः आवृषायन्मधूनऋतस्य योनिमक्षिपन्नर्तवृत्तामिवद्योः बृहस्पतिरुद्धरन्नस्मानो गाभूम्याहुज्ञे भवित्वसम् बिभेद अपज्योतिषातमो अन्तरिक्षारुद्रस्यपालमभवात आचत् बृहस्पतिरनमृस्या बलस्याभ्रमे भवाद आचक्र आगाः
बलश्च बीजोजसंभेद्बृहस्पतिरग्नितपो विरक्तैः तद्भन्न जिह्वा परिविष्टमाददाविन्निधि प्रगृणो दुःश्रियाणाम् बृहस्पतिरमदहित्यदासाम् नामस्वदीनाम् सदने गुहायत् आन्देव भित्त्वा सकुलस्य गर्भमुदुःश्रियाः पर्वतस्यत्मनायत् अस्नावीनद्धम् मधुपर्यवस्यम् मत्स्यन्नधीरमुदनिक्षियन्तम् निष्ठब्दभारतपतन्न वृक्षात् बृहस्पतिर्विरवेणाधिकृत्य सोढामविन्दः सस्वा अस्सो अग्निन्दो अर्केण विभवाधेतमांसि बृहस्पतिर्गो वपुषो बलस्य निर्मज्जानम् न पर्वणो जभारा इमेव पन्नामूषितामनानि बृहस्पतिना कृपयद्बलोगाः अनाटकृत्यमा पुनश्च कारयात् सूर्यामासामिध उच्चरातः अभिश्यामन्नकृशनेभिरस्त्वम् नक्षत्रेभिः पितरोद्यामपिंसन् तात्याम् तमो अदधर्ज्योतिरहन् बृहस्पतिर्भिरदद्रिम् विदद्गाः इदमकर्मणमो अभ्रियायय पूर्वीरन्वानो न वीति बृहस्पतिः हि गोभिः सोऽश्वैः सवीरेभिः सगृह्णावयोधात् भद्राग्नेर्वध्यस्वस्य सन्दृशो वामी प्रणीतिः सुरनामुपेतयः यदीन्दुमित्राविशो अद्य इन्धते घृतेनाहूतो जरतेदविद्युतत् घृतमग्नेर्वध्यस्तस्य वर्धनम् घृतमन्नम् घृतम् वस्य वेदनम् घृतेनाहूतमुर्विया विपप्लथे सूर्य इव रोचते सर्पिराश्रुतिः यत्ते मनुर्यजनीकम् सुमित्रस्य वीधे अग्ने तदिदम् नवीयः स देवच्छोजसगिरो जगस्वसवाजम् दर्शिष इह स्रवोधाः यन्त्वा पूर्वमीलितो वध्यस्वस्य वीधे अग्ने सयुतम् चूढस्व स्तनस्तिपा उत भवातनोपादात्तम् रक्षस्व यदिदम् ते अस्मे भवाद्युम्नीवाध्यस्वोदगोपामात्तादारीशभिमादर्जनानाम् सूराय वरिष्ठश्च बालस्तु मित्रप्रणवो सम्वाद्यस्त्वस्य नाम समद्रया पर्वत्या आवसो निराधा वृत्तान्यार्यायेथ सूराय वदष्टश्च वनो जनानाम् तमग्ने वृतनायोऽङ्घ्रभिष्टाः दर्बृहदक्षायमग्निः सहस्रस्तरीः सतनीतर्भा युमाच्चर्मृज्यमानस्तु मित्रेषु जेनयो देवयत्सु हेधेनुस्तु दुःखा जातवेदो दष्टदेव समनस बद्धुः दक्षिणावद्भिरग्ने सुमित्रेभिर्विद्यते देवयद्भिः एवास्तित्ते अमृता जातवेदो महिमानम् बाध्यस्तप्रवोचन्
यत्संपृच्छम् मानुषीर्विषायन्तम् प्रभिरजयस्तावृदेभिः इदेव पुत्रमाभिपरुपस्ते त्वामग्ने वध्यस्तस्य पर्यन् गानोऽस्य समिधम् जविष्ठोदपूर्वाङ्गवनो नाथतश्चित् तस्मादग्निर्वध्यस्वस्य रथोन्नृभिर्जिगाय सुतसो भवद्भिः समानम् जिरहरितक्रभारोपग्राधम् तमभिनद्वृधश्चित् अयमग्निर्वध्यस्वस्य वृत्तासनगात्रेभ्यो नमसोपवाच्याः तनो अयामि मृतवापिजामि नभितिष्ठदद्धरो वाध्यस्व అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.